श्रीदेवी कूष्माण्डस्तोत्रम्। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। हंसरैमे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। हंसरैमे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगम्कुचां कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। हंसरैमे शिरः पातु कूष्माण्डे भवनाशिनीं हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगम्कुचां कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनी। हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां कुगम्पुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनी। जयं दाधनदा देवी कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनी। हसलकरीं नेत्रे च हसरौश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुम्बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां कुगम्पुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनी। जयं दाधनदा देवी कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरै मे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरैमे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतिस्थितां चतुर्थं दुर्गा त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गीं स्मेरमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दा धनदा देवी कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणीं। चराचरेश्वरी देवी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणीं। परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहम्। हंसरैमे शिरः पातु कूष्माण्डे भवनाशिनीं। हसलकरीं नेत्रे च हसरौश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव ॐ बीजं सर्वदावतु। इति श्रीदेवी कूष्माण्डा स्तोत्रम् एवं कवचं सम्पूर्णम्।